मस्तपश्यमस्तपो दानन्तपो तपो भवस्वर्ब्रह्मैतदुपास्यैतत्तपः यथा वृक्षस्य सम्पुष्पदस्य दोराद्गन्धो वात्येवं पुण्यस्य कर्मणो गन्धो वासि यथा सिद्धाराङ्कत्तेव हितामवक्रामे यद्यभे हवा विश्वविष्यामि पतिष्यामि त्वेवममृतादात्मानं जुगुप्सेतु सर्वसोमोतिरात्र उत्तममहर्भवति ये सर्वस्य जित्ये सर्वमेव तेन प्रोति सर्वं जयति तस्य ते पवित्रवते पवित्रवते ते तस्य ते पवित्रवते हे पवित्रवते पवित्रवते ते ते पवित्रवते पवित्रेण पवित्रेण पवित्रवते ते ते पवित्रवते पवित्रेण पवित्रवते पवित्रेण पवित्रेण पवित्रवते पवित्रवते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रवते पवित्रवते पवित्रेण यस्मै पवित्रपद इति पवित्र पते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रेण यस्मै कंगं यस्मै पवित्रेण पवित्रेण यस्मै कं यस्मै कंगं यस्मै यस्मै कं पुने पुने कं यस्मै यस्मै कं पुने कंगं पुने तत्तत् पुने कंगं पुने तत् पुने तत्तत् पुने पुने तच्छकेयं शकेयं तत् पुने पुने तच्छकेयं तच्छकेयं शकेयं तत्तच्छकेयमिति शकेयं तत्तच्छकेयमिति शकेयमिति शकेयं शकेयमित्याह हेति शकेयं शकेयमित्याह इत्याह हेतीत्याह शचमाशचमाहेतीत्याह शचम् आहा शचमाशचमाह हाशचमे वै वाशचमाह हाशचमेवा आशचमे वै वाशचमाशचमे वैतामेतामे वाशचमाशचमे वैताम् आशिषमित्या शिशम् हे वैतामेतामे वै वैतामैतामे वै वैतामा एतामैतामेतामाशास्ते शास्त ऐतामेतामाशास्ते आशास्ते शास्त आशास्ते शास्त इति शास्ते कादुपागं सुसवनं वाच ऐन्द्रवायवम् रक्षक्रतुभ्यां मैत्रावरुणं श्रोत्रादाश्विनं चक्षुचक्रामन्धना आत्मन आग्रयणम् अङ्गेभ्य उख्यम् आयशो ध्रुवम् पुष्पाभ्यो वा एष देवताभ्यो जुहोति योऽग्निहोत्रं जुहोति यथा खलु वैधेनं तीर्थे तर्पयति एवमग्निहोत्री यजमानं तर्पयति तृप्यते प्रजया पशुभिः प्रसवर्गल्लोकं जानाति पश्यति पुत्रम् पश्यति पौत्रम् प्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषाग्निहोत्रं जुह्वति य उजेन देवं वेद शतमानं भवति शतायः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति అయ్యా సూర్యనారాయణమూర్తి గారు, మీరు ఇంత శ్రమ కోర్చి వచ్చి మా పూజ స్వీకరించినందుకు మీకు మరొక్కసారి నా ధన్యవాదాలు కృతజ్ఞతలు ఆవిష్కరిస్తున్నాను. స్వస్తి. రేపు ఉదయం 8 గంటలకి జరిగేటటువంటి విద్యార్థుల సరస్వతీ పూజా కార్యక్రమంతో స్వర్ణభారతి ఆడిటోరియంలో తిరిగి కలుసుకుందాం. సాయంకాలం 6:30 యథాతథంగా ప్రవచన కార్యక్రమం ఈ ప్రాంగణంలోనే ఉంటుంది.